अस्य श्रीमहालक्ष्मी सहस्रनामस्तोत्रमहामन्त्रस्य श्रीमहाविष्णुर्भगवान् ऋषिः, अनुष्टुप् छन्दः, महालक्ष्मीः देवता, श्रीं बीजम्, ह्रीं शक्तिः, ह्रैं कीलकम्। मम सर्वपीठा परिहारार्थम्, सर्वदुःखदुरितदारिद्र्यविनाशार्थम्, सर्वाभीष्टसिद्ध्यर्थम् च श्रीमहालक्ष्मी प्रसादसिद्ध्यर्थे जपे विनियोगः। ध्यानम्। पद्मानने पद्मकरे सर्वलोकैकपूजिते, सान्निध्यं कुरु मे चित्ते विष्णुवक्षस्थलस्थिते। भगवद्दक्षिणे पार्श्वे श्रियं देवीम् अवस्थिताम्, ईश्वरीं सर्वभूतानां जननीं सर्वदेहिनाम्, चारुस्मितां चारुदतिं चारुनेत्राननभ्रुवम्, शुकपोलां सुकर्णाग्रन्यस्तमौक्तिककुण्डलाम्।